परमजी शक्तितः 2025 फरवरी मासः सफलः अभवत्। अत एव मासिक परम निवेदनः पप्रवा 1तः 8पर्यन्तं परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदं शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। पप्रवा 9। परम जी अस्मिन् परम निवेदने स्वस्य दिव्य शक्तिं देहि। फरवरी मासे मम कृते च P3Y कृते लाभप्रदं कृत्वा अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। मया स्वदेशः समृद्धः कर्तव्यः। अधिकं धनम् आगच्छति, न्यूनः व्ययः तत् कुरु। धनस्य समुचितरूपेण उपयोगः करणीयः। अहं P3Y प्रचारार्थमपि व्यययिष्यामि। ऋणमुक्तिं ददातु। धनेन प्रगति तथा व्यापारे प्रगति कृत्वा अपि अहं परमजी सम्मुखे तथा च डॉक्टर अजित सम्मुखे विनयशीलः भविष्यामि। P3Y कृते समयं गृह्णामि। चार्टर्ड अकाउण्टण्ट् इत्यादयः मम पक्षे एव तिष्ठन्ति। गुरुवासरे आयवृद्धि P3Y कक्षायां भागं गृह्णात्। अहं जनान् वक्ष्यामि। आयवृद्धिवर्गे चिकित्साशक्तिसत्रं भविष्यति, यत् कस्यापि रोगात् राहतं दास्यति। मम शारीरिकविकासः शीघ्रं भवतु। मम लक्ष्याणि सिद्धानि भवन्तु। मम लम्बितं कार्यं शीघ्रं सम्पन्नं कुर्वन्तु। अस्मिन् मासे अहं यत् करोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु। यशः ददातु। अहम् अति उत्तमं P3Y प्रचारकः भवितुम् इच्छामि, तथा च परमजी इत्यस्य प्राणिनः अन्वेष्टुम् इच्छामि। मिशन समृद्धि। P3Y शक्तितः मम क्षेत्रस्य अन्तः सप्ताहे 1तः 10 घण्टापर्यन्तं जनानां कृते गुड्लक् पत्रकार्ड् प्रदास्यामि। अहं प्रति बुधवासरे, मासस्य अन्तिमबुधवासरे च मम प्रचारकार्यस्य सूचनां डॉक्टर अजिताय करिष्यामि। अहं कृषकान् वदामि, P3Y इत्यस्य शक्तिना अधिकानि सस्यानि भविष्यन्ति। पशूनां दुग्धस्य वर्धते, गुणवत्ता वर्धते, महत्तलाभः भविष्यति। साहसं ददातु। अज्ञातजनानां कृते P3Y इत्यस्य प्रचारार्थं साहसं ददातु। P3Y इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः P3Y कर्ता अस्मि। अन्येषाम् अपि करिष्यामि। फरवरी मासे अस्मिन् शिशिरऋतौ शरीरं मनः च स्वस्थं भवति। रोगप्रतिरोधकशक्तिः च वर्धते। शीत, मलेरिया, डेंगू आदि न पीडित करे। यदि रोगः भवति तर्हि पप्रजलात् दूरं तिष्ठन्तु। मासस्य अन्तिमे रविवासरे रोगनिवारण P3Y कक्षायां भागं गृह्णात्। मनः च मम कृते P3Y कृते सुखी कुरु। अहं प्रतिदिनं परमयोगं करिष्यामि। 3 वारं नित्यं परमयोगं, 3 वारं वा अधिकवारं विशेष परमयोगं च करिष्यामि। सद्बुद्धिः वर्धयन्तु। सम्यक् शीघ्रं च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषान् निष्कासयन्तु। परमध्याने दिव्यः अनुभवः भवतु। ऊर्जावान् उत्साही च तिष्ठतु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय P3Y सार्वजनिककार्यमपि कर्तव्यम्। अहं शुक्रवासरे P3Y इंटरनेशनल क्लब मीटिंग, परमजी वचन वाचन एवं परमजी ध्यान कक्षायां भागं गृह्णामि। अहं जनान् वक्ष्यामि। शुक्रवासरस्य कक्षायां दत्ताः इच्छापूर्तिः, दुःखनिवृत्तिः च
कार्यक्रमाः लाभप्रदाः सन्ति। फर्वरी मासे पितृवाय इत्यस्य तार्किकप्रचारस्य विशेषबुद्धिः शक्तिः च ददातु। अहं दैनिकं साप्ताहिकं च ऑनलाइन P3Y कक्षा P3Y THF अथवा अन्यशाखा चेनलेषु भागं गृह्णामि। अहं देशे विश्वे च विपत्तिग्रस्तानां जनानां कृते गुड्लक् पप्रकार्ड् प्रदास्यामि। पप्र परं योगं च पाठयिष्यामि। अहं जनानां कृते P3Y इत्यस्य 3 महानसूत्राणि कथयामि। एकं सत्यं, P3Y शक्तिना सह कार्यकर्तव्यम्। विश्वे एतादृशी विधिः नास्ति यस्मिन् P3Y शक्तिः कार्यं न करोति। द्यौ पात्रता, प्रामाणिकता, आज्ञापालन, वीरता। हसन भव मां हसन भव। P3Y कक्षासु उपस्थिताः भवन्तु। उमरगामं गच्छन्तु। त्रय जयघोष। उपदेशं विना मोक्षः नास्ति। मम कुले शान्तिः सुखं च भवतु। मया अनावश्यक क्रुद्धं न कर्तव्यम्। बालकाः अग्रे गच्छन्ति, उत्तमाः भवन्ति, तेषां सम्यक् मार्गदर्शनं प्राप्नुवन्तु। उत्तमं सङ्गतिप्रदत्वम्। बोर्ड तथा स्पर्धात्मकपरीक्षायां छात्रान् वक्ष्यामि। P3Y शक्तिः अधिका सफलतां दास्यति। परीक्षायाम् उत्तम अङ्काः प्राप्स्यथ। मम सद्बुद्धिः ददातु। बालकानां कृते P3Y इत्यस्य 16 संस्कार ददातु। सत्यं शिक्षयतु। अहं प्रतिदिनं बालकान् कुशलविद्यार्थीपरं निवेदनं पाठयिष्यामि। परमविद्यामन्त्रस्य दीक्षां च प्रदास्यामि। गृहे धनवृद्धिहेतु परमलक्ष्मीमन्त्रस्य अपि करिष्यामि। P3Y गर्भगीता इति पठिष्यामि। पितृभ्यः शान्तिं ददातु। पितृदोष वास्तुदोष सर्वदोषहरे। ग्रहाणां दुष्प्रभावः, शत्रुस्य दुष्टदृष्टिः, हानिकारकसङ्गतिः, भूताः, आर्थिकसमस्या, दुर्घटना, अग्निः, भूकम्पः, तूफानः, प्राकृतिकविपत्तिः, अतिशयशीतः, नकारात्मकविचाराः इत्यादयः बाधाभ्यः मम परिवारस्य च रक्षणं कुर्वन्तु। गम्भीरस्थितिः न उत्पद्यते। यदि आगच्छति तर्हि अहं P3Y शक्तिना सह पारं करिष्यामि। अधिक P3Y शक्ति इच्छुक कट्टर P3Y कर्ता परमजी इत्यस्य आदेशानुसार उमरगाम PDME यात्रां निरन्तरं करिष्यति। उमरगाम PDME यात्राकक्षायां भागं गृहीत्वा पितृदोषात् निवारणं भवति। उमरगामे परमजीनां PDME शक्ति कुम्भशक्ति स्थापितः अस्ति। प्रयागराज कुम्भस्य स्नानानन्तरं वा कस्यापि यात्रायाः अनन्तरं वा उमरगाम PDME यात्रायां यात्रा अधिका फलप्रदः भविष्यति। उमरगाम PDME यात्रा पितृशान्तिकक्षा 2025 फरवरी 9 रविवासरे प्रातः 9:30 वादने कक्षायाम् अनन्तरं चिकित्साशक्तिविधिः भविष्यति। सर्वेभ्यः रोगिभ्यः सूचयन्तु। यः आगच्छति सः प्राप्स्यति। उमरगाम PDME केन्द्रे आगन्तु ऑनलाइन RSVP करिष्यति तथा च मोबाइल नंबर +91 88 499 69887 इत्यत्र अपि सूचितं करिष्यति। अहं P3Y पञ्चाङ्गे लिखितान् सर्वान् उत्सववर्ग प्रेमेण आचरिष्यामि। P3Y शाखा केंद्र सचिन स्थापना दिन एवं विद्यार्थी P3Y कक्षा फरवरी 2 महाशिवरात्रि फरवरी 26 अमावस्या अवरोध निवारण कक्षा
फरवरी सप्तविंशति फरवरी मासस्य प्रारब्ध परमजी भवद्भ्यः अर्पणम्। मम भाग्यं भद्रं कुरु। अस्य कारणात् अहम् एतत् मासिकं परं निवेदनं द्यो वा अधिकेभ्यः जनानाभ्यः प्रसारयिष्यामि। अहम् अस्मिन् मासे उत्तमं कार्यं करिष्यामि। P3Y कार्यकर्तॄणां सेवां करिष्यामि। तेषां प्रति सम्मानं करिष्यामि। सर्वेषां प्रति च उत्तमं व्यवहारं करिष्यामि। P3Y केन्द्रं स्वच्छं करिष्यामि। परमजीस्य आज्ञाम् अनुसरिष्यामि। वर्तमानसमये अपेक्षया मां सुखी, समृद्धं, शान्तं, स्वस्थं, आनन्दितं, शक्तिशालीं, वीरं, विनयशीलं च कुरु। मम फरवरी मासः P3Y शक्ति इत्यस्मात् उत्तमं पारितम्। आवश्यकता अनुसार रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजितः मोबाइल नंबर +91 9898772036 संपर्कं करिष्यामि। तथा च अहं डॉक्टर अजितस्य आज्ञानुसारं भविष्यति। पप्रवादशः इच्छा पूर्णा भवति। परमजी प्रति धनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्ति दास्यामि, अथवा परमजी 1 लीटर जलं वा 1 पुष्पं वा अर्पयामि। पप्रवा एकादशः इच्छा पूर्णा भवति। तदा अहं पकर मध्ये गुड्लक् पप्रकार्ड् 1 नूतनस्य व्यक्तिं प्रदास्यामि। अहम् एकम् ऑनलाइन P3Y कक्षायां भागं गृह्णामि। P3Y वेबसाइट p3ythf.com अहं गमिष्यामि। अहं मम चमत्कारिकं P3Y अनुभवं वाट्सएप्तः 1-2 मिनिट् मध्ये प्रेषयिष्यामि। मम गृहे P3Y परमज्ञान पत्रिका द्वितीयवर्षस्य 6th अंकः P3Y शक्ति से पुरुष विकास हिंदी गुजराती प्राप्स्यामि। एषः पत्रिकायाः वार्षिक सदस्यः भविष्यति। इति मासिक परम निवेदनम् एवं तस्य फलं परमजी भवद्भ्यः अर्पणम्।